नमस्कार रिसाइट श्री सरस्वती अष्टकम। शताने उच महामते महाप्राज सर्वशास्त्रविशारद अक्षीणकर्म बंधस्तु पुषोद्विज सतम यमश्च भावुस्मर परम पदम तन्मे ब्रूहि महामुने शौनक शौनकवाच इदमेव महाराज पृष्ठवांस्ते पितामहः भीष्मं धर्मविधां श्रेष्ठं धर्मपुत्रो युधिष्ठिरः युधिष्ठिर उवाच पितामहमहाप्राज्ञ सर्वशास्त्रविशारद बृहस्पतिस्तुता देवी वागीशेन महात्मना आत्मायं दर्शयामासं सूर्यकोटिसमप्रभं सरस्वत्युवाच वरं वृणीष्वभद्रं ते यत्ते मनसि वर्तते बृहस्पतिरुवाच यदि मे वरदा देवी दिव्यज्ञानं प्रयच्छ मे देव्ययुवाच हन्त ते निर्मलज्ञानं कुमतिध्वंसकारकं स्तोतत्रेणानेन ये भक्त्या मां स्तुवन्ति बृहस्पतिरुवाच लभते परमं ज्ञानं यत्परे अपि दुर्लभं प्राप्नोति पुरुषो नित्यं प्रसादतः सरस्वत्युवाच त्रिसन्ध्यं प्रयतो नित्यं पटेदष्टकमुत्तमं तस्य कण्ठे सदा वासं करिष्यामि न संशयः इति श्रीसरस्वती अष्टकं सम्पूर्णम् नमस्कारम्